मङ्गलं कौशलेन्द्राय महनीय गुणात्मने चक्रवर्तितनूजाय सार्वभौमाय मङ्गलम् वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तराङ्गाय मिथिलानगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मङ्गलम् पितृभक्ताय सततं भ्रातृभिः सह सीतया वन्दिता किल लोकाय रामभद्राय मङ्गलम् त्यक्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयमिनां धीरोधाराय मङ्गलम् सौमित्रिणा च जानक्या चापबाणसिधारिणे संसेव्याय सदा भक्त्या स्वामिने मम मङ्गलम् दण्डकारण्यवासाय खण्डितामरशत्रवे गृध्रराजाय भक्ताय मुक्तिदायास्तु मङ्गलम् सादरं शबरी दत्तफलमालाभिलाषिणे सौलभ्यपरिपूर्णाय सत्त्वोद्रिक्ताय मङ्गलम् हनुमत्समवेताय हरीशाभीष्टदायिने वालिप्रमथरायास्तु महाधीराय मङ्गलम् श्रीमते रघुवीराय सेतूल्लङ्घितसिन्धवे जितराक्षसराजाय रणधीराय मङ्गलम् विभीषणकृते प्रीत्या लङ्काभीष्टप्रदायिने सर्वलोकशरण्याय श्रीराघवाय मङ्गलम् आसाद्यनगरीं दिव्याभिषिक्ताय सीतया राजाधिराज राजाय रामभद्राय मङ्गलम् भद्राचलनिवासाय भद्राय परमात्मने जानकी प्राणनाथाय रामचन्द्राय मङ्गलम् श्रीसौम्यजा मातृपुणे कृपयास्मानुपेयुषे महते पवनाथाय रघुनाथाय मङ्गलम् मङ्गलाशासनपरिर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् रम्यजा मातृमुनिना मङ्गलाशासनं कृतम् त्रैलोक्याधिपतिः श्रीमान् करोतु मङ्गलं सदा कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि।